प्रणमामि महोदयाः। प्रणाम। नव किम् आरम्भः भवेत्? आं महोदय, इदानीं मङ्गलाचरणार्थं निवेदयामि। साहित्यशास्त्रस्य अस्मिन् दशरूपकरहस्योद्घाटनवर्गे भवद्भ्यः सर्वेभ्यः गुरुभ्यः संस्कृतानुरागिभ्यश्च नमः। सर्वेषां नमस्कारः। पुनः अद्य झारखण्डस्य पर्वणः कर्मपर्वणः इति सर्वेषां शुभकामना मङ्गलकामना च इति व्याझरामि। पुनः इदानीं अस्य दशरूपकरहस्योद्घाटनवर्गस्य प्रारम्भे अहम् अद्यतनं मङ्गलाचरणं कर्तुं सुश्री कालिन्दीपाण्डेयमहोदयां सादरं निवेदयामि। एषा महोदया विनोबा भावे विश्वविद्यालयतः स्नातकोत्तरं कृत्वा इदानीं चत्रा महाविद्यालय चत्रातः शिक्षाशास्त्रीं कुर्वती अस्ति। पुनश्च संस्कृतभारत्यामपि एका कार्यकर्त्रीरूपेण कार्यं करोति। इदानीं मङ्गलाचरणार्थम् अहं निवेदयामि महोदयाः। धन्यवादः। सर्वेभ्यो नमो नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तुवन्ति दिव्यैस्तवेदै साङ्गपदक्रमणोपनिषदै गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यश्चान्तं न विदुषुरासुरगणा देवाय तस्मै नमः। नमो नमः। शोभनम्। मत्पक्षतः अपि कर्मपर्वणः शुभकामनाः। भवती सम्यक् रूपेण मङ्गलाचरणं कृतवती, परन्तु उच्चारणे यत्र कुत्रापि
सामान्यः दोषः आसीत्, बहु विशिष्टः न, परन्तु एकत्र दोषः आसीत्। स्तुति इत्यस्य कृते अस्तुति इति भवती उक्तवती। वस्तुतः एषः अस्माकं भौगोलिक दृष्ट्या दोषः जायते, प्रायः इत्थं जनाः कुर्वन्ति। तस्मिन् विषये सम्भवतः भाषाविज्ञाने पूर्वस्वरागम इति कथ्यते। अर्थात प्रारंभे कस्यापि स्वरस्य उल्लेखः जायते। तर्हि स्तुति भवेत्, अस्तुति न भवेत्। भवतु। सम्प्रति अस्माकं पुनः कथयामि यत् विलम्बेन आगच्छन्ति, अत एव यः विलम्ब कारणात् एव अस्माकं एषः कार्यक्रमः न जातः आसीत्, परन्तु तत्र तस्य तस्मिन् विषये नूतन शिक्षा नीतौ संस्कृतस्य का स्थितिः अस्ति तद्दृष्ट्या जनाः स्वपक्षतः किञ्चित् परिवर्तनार्थं दद्युः इति। अस्तु, अधुना अत्र उक्तमस्ति यत् शृङ्गाररसः त्रिविधः भवति। यद्यपि सामान्यतया वयं जानीमः यत् शृङ्गारस्य रूपद्वयं भेदद्वयं भवति, परन्तु अत्र भेदत्रयं कृतमस्ति। अयोगो विप्रयोगश्च संभोगश्चेति सत्रिधा। तर्हि प्रथमस्य अयोगस्य, अयोग, योगस्य अभावः अयोग, अर्थात युक्तता यत्र न जायते, नायक नायिकयोः परस्परं मेलनं यावत् पर्यन्तं न जायते, सा स्थितिः भविष्यति अयोगस्य। तत्र अयोगः अनुरागेपि नवयोः एकचित्तयोः पारतन्त्रेण दैवात्वा विप्रकर्षात् असंगमः। तत्र नवयोः विप्रकर्षात् असंगमः, नवयोः असंगमः, अर्थात् नायक नायिकयोः मध्ये असंगमः भवति, संगमः न भवति, स एव अयोगः इति। परन्तु तत्र अन्यत् सर्वं भवति। एतस्मिन् विषये उक्तमस्ति यत् अनुरागेपि परस्परं द्वयोः मध्ये अनुरागः आगतः अस्ति, पुनश्च एकचित्तयोः, द्वयोः मध्ये एकचित्तता अपि जाता अस्ति, परन्तु पारतन्त्र्येण दैवाद्वा, पारतन्त्र्यं भवेत् अथवा दैववशात् भवेत्, परतन्त्रता वशात् भवेत् अथवा दैववशात् भाग्यवशात् भवेत्। तर्हि इत्थं यः विप्रकर्षः भवति येन असंगमः जायते, द्वयोः मध्ये, नायक नायिकयोः मध्ये संगमः न भवति, सा एव स्थितिः अयोगस्य भवति। अतएव अयोगः अर्थात योगः न, अर्थात अधुना पर्यन्तं द्वयोः मनसि अनुरागः तु आगतः, परन्तु तस्मिन् अनुरागे मेलनं न जायते, संगमः न जायते। कथं न संगमः जायते? अत्र कारणद्वयम् उक्तमस्ति। पारतन्त्र्य कारणात्, परतन्त्रता कारणात्, स्वाधीनता नास्ति एतत् कारणात्, अथवा दैववशात्, भाग्यवशात् इत्थं जायते। अनेन प्रकारेण
शृङ्गारस्य प्रथमः भेदः यः भवति सः अस्ति अयोगः इति। अग्रे भवामः। दशावस्था स तत्रादौ अभिलाषोऽथ चिन्तनम्। दशावस्था स तत्रादौ अभिलाषोऽथ चिन्तनम्। स्मृतिर्गुणकथोद्वेग प्रलापोन्माद संज्वराः। जडता मरणं चेति दुरवस्थं यथोत्तरम्। अभिलाषः स्नेहा तत्र कान्ते सर्वांग सुंदरे। दृष्टे श्रुते वा तत्रापि विस्मयानंद साध्वसा। साक्षात् प्रतिकृति स्वप्न छाया मायासु दर्शनम। श्रुति व्याजात सखी गीत मागदादि गुणस्मृते। अत्र उक्तमस्ति यत् अयोग शृंगारे अयोगावस्थायां द्वयोः मध्ये 10 अवस्थाः भवन्ति। नायक नायिकयोः चित्ते 10 अवस्थाः भवन्ति, 10 स्थितयः भवन्ति। दशावस्था स तत्रादौ अभिलाषोऽथ चिन्तनम्। तत्र आदौ अर्थात् 10 अवस्थासु मध्ये आदौ अभिलाषः भवति, अनन्तरं चिन्तनं भवति। इत्थं 10 अवस्थाः उक्ताः सन्ति। अभिलाषः, चिन्तनं, स्मृतिः, गुणकथा, उद्वेगः, प्रलापः, उन्मादः, संज्वरः, जडता, मरणं च। मरणस्य उल्लेखः पूर्वम् आगतः आसीत्। अहम् उक्तवान् आसम् यत् मरणस्य उल्लेखः न भवेत्, परन्तु ये काव्यकाराः भवन्ति ते मरणपर्यन्तस्य विवेचनं कुर्वन्ति। तर्हि इत्थं 10 अवस्थाः भवन्ति। 10 अवस्थासु मध्ये क्रमशः उपरि उपरि गच्छति। तर्हि सर्वप्रथमं भवति अभिलाषा, द्वितीयं भवति चिन्तनं, चिन्ता वा, तृतीयं भवति स्मृतिः, चतुर्थं भवति गुणकथा, गुणकथनं, तदनन्तरं भवति उद्वेगः, षष्ठे भवति प्रलापः, सप्तमे भवति उन्मादः, अष्टमे भवति संज्वरः, नवमे जडता, दशमे गत्वा मरणं चेति दुरवस्थं यथोत्तरं। यथोत्तरं दुरवस्थं, पर एकतः अन्यत् दुरवस्थं, दुः अवस्था अत्यधिकं कठिनं जायते। तर्हि इत्थं क्रमशः दुरवस्थायाः उल्लेखः जायते, अन्ते गत्वा तु मरणस्य स्थितिः आगच्छति इति। अस्य स्पष्टीकरणम् अत्र दीयते। अभिलाषा, अभिलाषा अर्थात् स्प्रिया, इच्छा। नायकः नायिकां प्रति, नायिका नायकं प्रति यदा इच्छां करोति, स्पृहां करोति, वाञ्छां करोति, अभिलाषां करोति, सा स्थितिः प्रथमतया भवति। तत्र कान्ते सर्वाङ्गसुन्दरे, सर्वाङ्गसुन्दरे कान्ते यः कान्तः अस्ति सः सर्वाङ्गसुन्दरः। कथ्यते यत् लैला भीति काली यः खिस्सा मशहूर है। तर्हि कान्तता या अस्ति सा कान्तता तस्याः मनसि भवति। अस्यैव उल्लेखः अस्ति। कालिदासः कुमारसम्भवस्य 5म सर्गे करोति। तथा समक्षं दहता मनोभवं पिनाकिना भग्नमनोरथा सति निनिन्दरूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता।
तत्र उक्तमस्ति यत् पार्वती अतीव सुन्दरी आसीत्, सा गर्वोन्नता आसीत्, यत् शिवः मह्यं द्रक्ष्यति तदा आकर्षितो भविष्यति। अब तस्मिन्नेव समये कामदेवः पञ्चबाणान् चालयिष्यति, परन्तु किं जातम्, कामदेवः एव भस्मः जातः। शिवः पार्वतीं दृष्टवान् अपि न। तदा सा कथयति तथा समक्षं दहता मनोभवम्, स्वसम्मुखमेव मनोभवं दहता कामदेवं दग्धीभूतं पश्यता तया, तथा समक्षं दहता मनोभवं पिनाकिना भग्नमनोरथा सती, भग्नमनोरथा सती पिनाकिना दह्यमाना निनिन्द रूपं हृदयेन पार्वती, सा पार्वती हृदयेन स्वकीयस्य रूपस्य निन्दां कृतवती। कथं कृतवती? यतो हि प्रिये सौभाग्यफला हि चारुता। तदेव रूपं रूपं भवति यः प्रियम् आकर्षयति। यदि तन्नास्ति सौन्दर्यं व्यर्थम्। इत्थम् अत्र कान्ते सर्वांग सुन्दरे अस्य अभिप्रायः इत्थं नास्ति यत् सर्वेपि नायकाः तथैव सुन्दराः एव केवलं भवन्ति किल? नहि, या नायिका भवति तस्याः मनसि तस्य सौन्दर्यं विराजते। इत्थमेव कान्ते सर्वांग सुन्दरे तस्याः मनसि सः सर्वांग सुन्दरः भवति। पुनश्च अस्य प्रतीतिः कथं भवति सर्वांग सुन्दरताया? दृष्टे श्रुते वा तस्य दर्शनमपि जायते, अथवा कोऽपि आगत्य तस्य वर्णनं करोति। यथा नैषधीयचरिते नलपार्श्वे आगत्य हंसः दमयन्त्याः चित्रणं करोति, पुनश्च सः दमयन्ती पार्श्वे गत्वा नलस्य चित्रणं करोति। तदा तु श्रुते अस्ति, श्रवणेनैव द्वयोः मध्ये अनुरागः आगच्छति। तर्हि दृष्टे श्रुते वा तत्रापि विस्मयानन्द साध्वसा। तर्हि तस्मिन् समये किं भवति? विस्मयः भवति, आनन्दः भवति, साध्वसः भवति वा। साध्वसः अर्थात् उद्वेगः भवति अथवा सम्भ्रमः भवति, उद्विग्नता जायते। तर्हि चित्ते विस्मयः जायते, आनन्दः जायते अथवा उद्विग्नता अपि जायते। पुनः अग्रे उक्तमस्ति साक्षात् प्रतिकृति स्वप्न छाया मायासु दर्शनम्। तर्हि नायकः नायिकां, नायिका नायकं प्रति नायकं कथं पश्यति? अत्र विविध रूपाः सन्ति। साक्षात् द्वावपि पश्यतः, अथवा प्रतिकृति तस्य चित्रादिकं भावचित्रं दृष्ट्वा अपि स्वप्ने अपि तस्य ज्ञानं जायते, अथवा छायां अथवा माया दृष्ट्या तस्याः वा दर्शनं जायते। पुनश्च श्रुति व्याजात् सखी गीतं मागधादि गुणस्तुते। श्रुत्या श्रवणेन व्याजात् श्रवणेन व्याजतः किंचित अन्यत् उच्यते, तस्य अभिप्रायः किंचित भिन्नं जायते, इत्थं व्याजः भवति। तर्हि श्रुति व्याजात् सखी गीतं, सखी गायनं करोति अथवा सखी तस्याः वर्णनं करोति, तस्य वर्णनं करोति, अथवा मागधादि गुणस्तुते। मागधा
मागधा अत्रत्र अत्र मगधनिवासिनः इति नास्ति, मागधा ये स्तुतिकर्तारः भवन्ति तेषां कृते मागध शब्दस्य व्यवहारः अस्ति। अत एव मागधानां गुणस्तुतेः अपि द्वयोः मध्ये यद्यपि दर्शनम् अपि नास्ति अधुना पर्यन्तं, तथापि द्वयोः मध्ये अनुरागस्य वर्धनं जायते। अतएव साक्षात् प्रतिकृति स्वप्न छाया मायासु दर्शन और श्रुति व्याजात सखी गीतम गीत मागधादि गुणस्तुते। इत्थं दश कामावस्थानाम् अत्र उल्लेखः अस्ति। एते ये दश कामदशाः उक्ताः सन्ति ते काव्यशास्त्रेषु अपि प्रसिद्धाः सन्ति, परन्तु कामशास्त्रदृष्ट्या एते अतीव महत्त्वपूर्णाः सन्ति। यथा मया उक्तम् अस्ति यत् मम खण्डात्मकं कार्यमस्ति मिलित्वा एव, तत्र कालिदास साहित्य एवं कामकला इत्यस्य द्वितीये भागे, प्रथमस्य भागस्य अहं किञ्चित् श्रावणं कृतवान् आसम्, द्वितीये भागे अस्ति कालिदास साहित्य एवं कामकला इत्यत्र कामदशा रतिभेद प्रेम विलास इति अनेन प्रकारेण अत्र अस्ति। अत्र त्रयः विषयाः विवेचिताः सन्ति। तर्हि प्रथमः विषयः अस्ति कामदशा, द्वितीयः विषयः अस्ति रतिभेदः, तृतीयः विषयः अस्ति प्रेम विलास इति। सम्प्रति अहं किञ्चित् कामदशा विषये मया तु विस्तरेण अत्र विवेचनं कृतमस्ति, परन्तु तस्य मया एका सारिणी अत्र निर्मिता अस्ति। ये विविधाः शास्त्रकाराः सन्ति ते कथं केन प्रकारेण दश कामदशानाम् उल्लेखं कुर्वन्ति, अस्य विवेचनं मया यत् कृतमस्ति, विस्तरेण विवेचनमस्ति। एकैकस्य कः केन प्रकारेण परिभाषां ददाति तस्य पूर्णतया मया अत्र विवेचनं कृतमस्ति, परन्तु अत्र केवलं कथयतु एट ए ग्लान्स् मया के किं कथयन्ति, कति अवस्थाः ते स्वीकुर्वन्ति, तेषां ग्रन्थस्य किं नाम अस्ति इत्यादिकम् अत्र वर्णितमस्ति। अत्र मया शास्त्रकाराः के सन्ति, शास्त्र नाम किमस्ति, दशा नाम किमस्ति, ते सर्वे कामदशा इति शब्दं न उक्तवन्तः सन्ति, कथं ते नाम परिवर्तनं कृतवन्तः सन्ति इति अस्ति, पुनश्च संख्या कति अस्ति, अधः के काः काः दशाः सन्ति, काः काः अवस्थाः सन्ति, तासाम् अत्र उल्लेखः अस्ति। यथा सर्वप्रथमं भरतः, यद्यपि भरतस्य कालनिर्धारणं कर्तुं न शक्यते, केचन तु कथयन्ति यत् पंचम षष्ठ शतक ख्रिस्त शतक पूर्वम् एषः जातः अस्ति, परन्तु अस्माभिः एषः ईस्वी पूर्व प्रथम शताब्द्यां स्वीकृतः अस्ति। तथैव वात्स्यायनः अस्ति, यः सोऽपि तत्कालीनः एव मया स्वीकृतः अस्ति। तदनन्तरम् एकः अस्ति भिक्षु पद्मश्री, यः नवम शताब्द्याम् अभवत्। तदनन्तरं रुद्रटः अपि नवम शताब्द्याम्। तदनन्तरं सागर नन्दी, सोऽपि सः दशम शताब्द्याम्।
पुनश्च धनञ्जयः अपि 10 रूपकं वयं विवेचयामः। सोऽपि दशम शताब्द्याः अस्ति, परन्तु तस्य कालः निर्धारितः अस्ति 974 ईस्वी से 996 ईस्वी। एतस्मिन् समये सः निश्चयः आसीत्। पुनः भोजराजः, अस्य समयः अस्ति 1005 से 1074 ईस्वी। अनन्तरं शारदातनयः अस्ति, तस्य समयः अस्ति 1175 से 1257 ईस्वी। तदनन्तरं विद्यानाथः अस्ति, तस्य समयः अस्ति 13वीं शती का उत्तरार्ध। तदनन्तरं विश्वनाथः अस्ति, साहित्यधर्म, यस्य समयः अस्ति 1300 ईस्वी से 1384 ईस्वी। अनन्तरं रूप गोस्वामी, तस्य समयः अस्ति 1470 से 1554 ईस्वी। इत्थम् एतेषां सर्वेषां मया सिद्धान्तानां विवेचनं कृतमस्ति। पुनः भरतस्य शास्त्रस्य नाम अस्ति नाट्यशास्त्रम्। सः कामदशा इत्यस्मिन् स्थाने अनुरागावस्था इति शब्दं कथयति। तथैव वात्स्यायनः, तस्य ग्रन्थस्य नाम अस्ति कामसूत्रम्। सः कामस्थान इति शब्दं ददाति। कामदशा इत्यस्य स्थाने कामस्थानम् इति सः शब्दं ददाति। भिक्षु पद्मश्री, यह नागर सर्वस्वस्य रचयिता अस्ति, सः मनोभवावस्था, मनोभव मनसि जायमानः यः भवति, तादृशी अवस्था मनोभवावस्था इति। रुद्रकः यः अस्ति, सः शृङ्गारतिलकस्य रचयिता अस्ति। सः कथयति स्मरदशा। सागरनन्दी नाटक लक्षण रत्नकोशस्य रचयिता अस्ति। सः कथयति मन्मथदशा। पुनश्च दशरूपकः, धनञ्जयस्य दशरूपकं, तत्र अयोग शृङ्गारस्य अवस्था सम्प्रति वयं दृष्टवन्तः एव। अयोग शृङ्गारस्यैव 10 अवस्थाः भवन्ति, अत एव अयोग शृङ्गारस्य 10 अवस्थाः इति। तदनन्तरं भोजराजः यः अस्ति, सः सरस्वती कण्ठाभरणस्य रचयिता अस्ति। सः अवस्थानां नामकरणं करोति प्रेम पुष्टयः इति। अग्रे शारदातनयः यः अस्ति, सः भावप्रकाशनस्य रचयिता अस्ति। सः मन्मथावस्था इति शब्दं ददाति। विद्यानाथः प्रतापरुद्रीयस्य रचयिता अस्ति। सः शृङ्गारावस्था इति शब्दं ददाति। विश्वनाथः साहित्य दर्पणस्य रचयिता। सः पूर्वराग की दशाएं, पूर्वरागस्य दशा इति सः विश्वनाथः कथयति। रूप गोस्वामी, यह उज्ज्वल नीलमणौ अस्य विस्तरेण विवेचनं करोति। सः कामदशायाः त्रेधा विभाजनं करोति। कामदशा अपि तिस्रः भवन्ति। प्रौढान्तर्गता, समञ्जसान्तर्गता, प्रवासान्तर्गता। अनेन प्रकारेण 10 भेदाः तैः कृतमस्ति। भरतः 10 अवस्था स्वीकरोति। वात्स्यायनः अपि 10, भिक्षु पद्मश्री अपि 10, रुद्रटः अपि 10, सागरनन्दिः अपि 10, धनञ्जयः अपि 10, भोजराजः 12 दशाः स्वीकरोति। शारदातनयः एकतः 10 कथयति, अपरतः 12 अपि कथयति। विद्यानाथः अपि 12 कामदशाः स्वीकरोति। विश्वनाथः पुनः 10 कथयति।
रूप गोस्वामी त्रिधा विभाजनं करोति, परन्तु त्रिष्वपि स्थानेषु दश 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 इति उल्लेखं करोति। तत्र नाम्नः अपि भेदः अस्ति। अहम् एकं कार्यं करोमि, वाट्सप् समूहे इदं चार्ट् यदस्ति तं प्रेषयिष्यामि अद्य। आं महोदय, बहु उत्तमं भविष्यति अस्माकं कृते। अनेन इदं तु ज्ञानं भविष्यति यत् के शास्त्रकाराः सन्ति तेषां काः रचनाः सन्ति, पुनश्च तेषां समयः कः भविष्यति इत्यादि रूपेण अत्र संक्षेपेण विवेचनम् अस्ति। अहं वक्तुमिच्छामि यत् एते ग्रन्थाः मत्पार्श्वे सन्ति, तान् ग्रन्थान् दृष्ट्वा एव मया सर्वं लिखितमस्ति। अस्तु, अत्र केवलं भरतेन सह धनञ्जयस्य कथं तारतम्यम् अस्ति अस्य केवलम् उल्लेखं करोमि। भरतः अपि प्रथमाम् अवस्थाम् अभिलाषं कथयति, धनञ्जयः अपि अभिलाषः कथयति। भरतः चिन्ता कथयति, परन्तु एषः चिन्तनं कथयति। भरतः अनुस्मृतिः कथयति, परन्तु एषः केवलं स्मृतिः इति शब्दं कथयति। भरतः गुणकीर्तनं कथयति, परन्तु एषः गुणकथा इति कथयति। भरतः उद्वेगः कथयति, एषः अपि उद्वेगः कथयति। भरतः विलापः कथयति, एषः प्रलापः इति कथयति। भरतः उन्मादः कथयति, एषः अपि उन्मादः कथयति। भरतः व्याधि कथयति, परन्तु व्याधि इत्यस्य स्थाने संज्वर भावः सैव अस्ति। पुनश्च भरतः जडता कथयति, एषः अपि जडतां स्वीकरोति। तथैव अन्तिमाम् अवस्थां मरणम्, एषः अपि मरणं स्वीकरोति। इत्थं दश नामानि प्रायः समानानि सन्ति अथवा पर्यायवाची रूपेण सन्ति। पुनश्च एकं विषयं वक्तुम् इच्छामि यत् सर्वेपि शास्त्रकाराः ते 10 स्वीकुर्वन्तु अथवा 12 स्वीकुर्वन्तु, अथवा यः रूपगोस्वामी अस्ति सः त्रिधा विवेचनं करोतु, तत्र नामानि भिन्नानि भिन्नानि सन्ति, परन्तु सर्वेषाम् अन्तिमावस्था मरणावस्था अस्ति। सर्वेपि अन्ते मरणमिति स्वीकुर्वन्ति। इत्थं कामदशायाः चित्रणम् अनेन प्रकारेण अस्ति। अहम् अद्य इदं प्रेषयिष्यामि, यद्यपि बहु सूक्ष्मतया अत्र विवेचनम् अस्ति, अन्यथा पृष्ठस्य आकारः बृहत् भवेत्, अत एव अतीव सूक्ष्म फॉन्ट रूपेण अत्र दत्तमस्ति। तथापि अहं चिन्तयामि यत् कार्यं चलिष्यति। अस्तु, तर्हि इत्थं 10 अवस्थाः सन्ति कामस्य। पुनः एकवारं पश्यामः। दशावस्था तत्रादौ अभिलाषोऽथ चिन्तनम्। इत्थं 10 अवस्थाः भवन्ति। तत्र आदौ अभिलाषः, तदनन्तरं चिन्तनं, तदनन्तरं स्मृतिः, तदनन्तरं गुणकथा, पुनः उद्वेगः, तदनन्तरं प्रलापः, तथा उन्मादः, पुनः संज्वरः, जडता, मरणं च। इत्थं 10 अवस्थाः भवन्ति। दूरवस्थं यथोत्तरम्। क्रमशः एताः अवस्थाः पूर्वतः अतीव दुरवस्थाः भवन्ति। इत्थं तत्र तीव्रता आगच्छति क्रमशः। अभिलाषः, स्पृहा। अभिलाषः कः भवति? स्पृहा, इच्छा, वाञ्छा। तत्र
तत्र कान्ते सर्वांग सुंदरे, सर्वांग सुंदरम कांतम दृष्ट्वा तस्य प्राप्त्यर्थम या स्पृहा जायते सः अभिलाष, सा स्पृहा एव अभिलाष। कथं प्राप्यते? तत्र उच्यते यत् दृष्टे श्रुते वा तत्रापि विस्मयानंद सातोषा, किंचित विस्मयं स्यात्, आनंदः स्यात्, अथवा उद्वेगः स्यात्, उद्विग्नता स्यात्, तदा तु तस्य प्राप्त्यर्थं प्रयत्नः मनसि भविष्यति। अतएव दृष्टे श्रुते वा विस्मयः भवति, आनन्दः भवति, अथवा सात्वसः अर्थात् उद्वेगः भवति, अथवा संभ्रमः अपि वक्तुं शक्यते। पुनश्च अग्रे अस्ति साक्षात् प्रतिकृति स्वप्न छाया मायासु दर्शनम्। साक्षात् प्रतिकृतिः स्वप्नम, स्वप्नः स्यात्, छाया स्यात्, माया इत्यादि दर्शनात् तस्य ज्ञानं भवति। पुनश्च श्रुति व्याजात् सखी गीतम, सखी भी गायनं, गायनम् अर्थात् तेषां वर्णनम् अपि कर्तुं शक्यते। तर्हि सखी द्वारा नायकस्य यदा वर्णनं क्रियते तेनापि अस्य ज्ञानं भवति। पुनश्च मागधादिस्तुते, तत्र यथा हंस सः वर्णयति तत्र मागधस्तुते वक्तुं शक्यते। तर्हि मागधादि गुणस्तुते अनेन प्रकारेण द्वयोः मध्ये परस्परम् अनुरागः यः भवति सः अयोगावस्थायां भवति। अस्य ध्यानं निश्चयेन भवेत् यत् अधुना पर्यन्तं द्वयोः मेलनं न जातमस्ति इति अयोगः, योगः न जातः अस्ति इति अयोगः। भवतु किं कुर्मः, अस्य विवेचनं किञ्चित् अधिकम् अस्ति, परन्तु समापनमेव जायमानमस्ति। परन्तु शृङ्गारस्य विवेचनं किञ्चित् विस्तरेण अस्ति। किं कुर्मः, पूर्णं विवेचनं भवेत्। अग्रे अपि भवितुं शक्नोमि। प्रणमामि सर्। अग्रे अपि भवितुं शक्नोमि। तर्हि भवतु किञ्चित् उक्त्वा तदनन्तरं किञ्चित् उक्त्वा अग्रे अपि भवितुं शक्नोमि। अग्रे अन्येषां रसानां विवेचनं भविष्यति। भवतु तर्हि भेदत्रयं कथं भवति अस्य उल्लेखः भवेत्। अग्रे अस्ति सानुभाव विभावास्तु चिन्ताद्याः पूर्वदर्शिताः। अनुभावक्रमे चिन्ता इत्यस्य वर्णनं कृतमस्ति। तर्हि अन्येषां सर्वेषाम् उल्लेखः पूर्वम् आगतमस्ति। ते सर्वेषां परिभाषा अत्र आवश्यकी नास्ति इति धनञ्जयः कथयति। अग्रे अस्ति दशावस्तमाचार्यैः प्रायोवृत्त्या निदर्शितं महाकवि प्रबन्धेषु दृश्यते तदनन्तता। अत्र कथयत् धनञ्जयः यद्यपि भारतस्य खण्डनं कर्तुं नेच्छति, परन्तु भिन्नप्रकारेण तस्य खण्डनमपि करोति। सः कथयति यत् अनेन प्रकारेण विविधा अवस्था भवितुमर्हन्ति, परन्तु अत्र दशावस्तमाचार्यै, आचार्यै अर्थात् अस्माकं ये पूर्वाचार्याः सन्ति तैः आचार्यैः 10 अवस्थाः स्वीकृताः सन्ति। अतएव अहमपि 10 अवस्थाः भवन्ति इति अहमपि स्वीकरोमि इति एषः निर्दिशति। तत्र कथयति प्रायोवृत्त्या निदर्शितः। प्रायशः
साक्षात्काराः सन्ति तैः इत्थं 10 अवस्था प्रायः निदर्शिताः सन्ति, तासाम् उल्लेखः कृतः अस्ति, अत एव अहमपि स्वीकरोमि। परन्तु सः कथयति अग्रे यत् महाकवि प्रबन्धेषु दृश्यते तदनन्तरं महाकाव्य प्रबन्धेषु महाकाव्यात्मके प्रबन्धेषु, यद्यपि प्रबन्ध काव्यं महाकाव्यम् एव कथ्यते, परन्तु अत्र महाकाव्य प्रबन्ध द्वयोः शब्दयोः एषः उल्लेखः कृतवान् अस्ति। तर्हि महाकवि प्रबन्धेषु महाकवीनां यत् प्रबन्धकाव्यादिकं भवति अर्थात् महाकाव्यादिकं भवति तत्र अनन्तता दृश्यते। 10 अवस्थानन्तरमपि अनेकाः अवस्था तत्र वर्णिताः दृश्यन्ते। अत्र उच्यते दृष्टे श्रुते विलासाच्च किं नौत्सुक्यं प्रजायते अप्राप्तौ किं न निर्वेदो ग्लानिः किं नाति चिन्तनात्। सः कथयति यत् दृष्टे श्रुते अभिलाषाच्च, दृष्टे अथवा श्रुते नायकस्य दर्शनं भवति, नायिकायाः दर्शनं भवति, अथवा तद्विषये श्रवणं भवति। तर्हि दृष्टे श्रुते अभिलाषाच्च किं नौत्सुक्यं प्रजायते, किं औत्सुक्यं न प्रजायते, औत्सुक्यं तु आगच्छत्येव। यदा हंसः दमयन्त्याः चित्रणं कृतवान् तदा नलस्य मनसि औत्सुक्यं तु आगतमेव। तथैव सः हंसः यदा दमयन्ती पार्श्वे गत्वा नलस्य चित्रणं कृतवान् तस्मिन् समये तस्याः चेतसि अपि औत्सुक्यं आगतम्। तर्हि श्रुतेन एव अस्ति। सः कथयति चेतो न लङ्कामयते, सः कथयति, दमयन्ती कथयति अस्य अत्र श्लेषालङ्कारः अस्ति, तस्य अनेके अर्थाः जायन्ते। प्रारम्भे एव अस्ति चेतो न लङ्कामयते मदीयम्, चेतः न लङ्काम् अयते मदीयम्, मदीयं चेतः लङ्कां न अयते। लङ्कादेशस्य यः नृपतिः अस्ति तं प्राप्तुं नेच्छति। चेतो अनलं कामयते मदीयम्, मम मनः अनलं कामयते। यदि नलः न मिलिष्यति तर्हि अहम् अनलम् इच्छामि। अचेतः नलं कामयते, मम मनः नलं कामयते। अनेन प्रकारेण सः तु बहु उत्कृष्टः एतादृशः विद्वान् कोऽपि कविः संस्कृत साहित्ये न जातः अस्ति। नैषध सदृशं श्रीहर्ष सदृशः कोऽपि नाभवत्। श्रीहर्षः अपि तस्य विवेचनं जायते यत् तस्य पिता आसीत् श्रीवीरः, सः पराजितः जातः आसीत् काश्मीरीयेन केनापि विदुषा। एषा कथा प्रसिद्धा अस्ति, प्रायः सर्वे जानन्ति। तर्हि इत्थं तत्र किमस्ति, श्रुतेनैव औत्सुक्यं प्रजायते। औत्सुक्यस्य प्राप्तिः केवलं श्रुतेनैव, दृष्टे नास्ति, दर्शनं न जातमस्ति, तथापि श्रुतेनैव औत्सुक्यं प्रजायते। अप्राप्तौ किं न निर्वेदो ग्लानिः किं नाति चिन्तनात्। अत्र कथयति धनञ्जयः यत् अप्राप्तौ यदि प्राप्तिः न भविष्यति, नायकः नायिका न प्राप्तवान् तदा अप्राप्तौ किं न निर्वेदः न भविष्यति, ग्लानिः न भविष्यति और अति चिंतनं च न भविष्यति किम्
इत्थं निर्वेदः ग्लानि अतिचिन्तनादिकम् अपि एते भावाः दष्टा अवस्था भवितुमर्हन्ति। अनेन प्रकारेण भिन्नतया बह्व्यः अवस्था भवितुमर्हन्ति। अतएव परन्तु अहमपि 10 अवस्थानाम् उल्लेखं कृतवान् अस्मि, यतोहि अस्माकं पूर्वाचार्याः ये अभवन् ते सर्वे 10 अवस्थानां चित्रणं कृतवन्तः सन्ति। अतएव अहमपि एकादशायाः 10 भेदान् स्वीकरोमि। तर्हि दृष्टे श्रुते विलासाच्च किं नौत्सुक्यं प्रजायते। अत्र प्रश्नवाचक चिह्नमस्ति यत् दृष्टे वा श्रुते वा किम् औत्सुक्यं न प्रजायते। अभिलाषः यदा भवति तदा तत्र किम् औत्सुक्यं न प्रजायते, जायते। यावत्पर्यन्तं प्राप्तिः अस्ति योगः किं भवति, प्राप्तिः नास्ति, तर्हि अप्राप्तौ किं न निर्वेद। तस्मिन् समये निर्विण्णता चेतसि न जायते, ग्लानिः न जायते, अथवा अतिचिन्तनमपि न जायते। इत्थम् एते विषयाः अपि तस्याम् अवस्थायां जायन्ते। अतएव 10 अवस्थानन्तरम् अन्याः अपि अवस्थाः भवितुमर्हन्ति। तस्य विवेचनं ये महाकवयः अभवन् ते महाकवयः भिन्न भिन्न रूपेण अवस्थानां चित्रणं कृतवन्तः सन्ति इति धनञ्जयस्य अभिप्रायः। अस्तु, अद्य एतावदेव। अग्रे विप्रयोगविषये पुनश्च सम्भोगविषये उक्त्वा अस्य विस्तरेण विवेचनं करिष्यामि। अग्रे अन्यरसाः ये सन्ति तेषां विवेचनं भविष्यति। अस्तु, यदि कोऽपि प्रश्नः स्यात्। पुनश्च भवन्तः सर्वे वारं वारं कथयामि, विलम्बः कथं भवति। आगच्छन्ति सर्वे, ये सदैव आगच्छन्ति तेषां कृते अहं कथयामि। ये मध्ये मध्ये आगच्छन्ति गच्छन्ति च तेषां कृते न। कारकप्रकरणे अस्ति मासमधीते, तर्हि अध्ययनं निरन्तरं भवेत् इति कालाध्वनोरत्यन्तसंयोगे। तर्हि मासमधीते यदि मासपर्यन्तं निरन्तरम् अध्ययनं भवति तदा एव मासमधीते। अन्यथा मासस्य द्विरधीते, चतुरधीते, पंच अधीते इत्यादिकं रूपं भवति, तन्न भवेत्। ये आगच्छन्ति आगच्छन्ति। अतएव अहं तु घण्टापर्यन्तं वदामि। तस्य लाभः यदि नास्ति तर्हि किं करोमि। तर्हि ये यदि नेच्छन्ति तर्हि अस्य कार्यक्रमस्य कः लाभः भवतु। तर्हि अद्य कोऽपि प्रश्नः स्यात्, आशङ्का मनसि स्यात्। महोदय, यद् भवतां पुस्तकम् अस्ति मुद्रितं, तस्य मुख्यपृष्ठम् एकवारं कृपया दर्शयन्तु अत्र पूर्णरूपेण। इतोपि उपरि कृत्वा उपरि, आम्, इतोपि महोदय पूर्णम् इतोपि उपरि किञ्चित्। आम् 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 न किञ्चित्, आम् आम् आम्, इदानीं जातम्। इत्थं पृष्ठभागे अस्ति। आम् महोदय, जातम् इदानीं। यः भागः अस्ति तत्र त्रयः एव विषयाः विवेचिताः सन्ति। कामदशा, रतिभेद, प्रेमविलासिति। मया उक्तमेव आसीत् यत् चत्वारः मिलित्वा अस्य रचनां कृतवन्तः सन्ति, परन्तु मुख्यः भागः यः अस्ति यत्र शास्त्रविवेचनं करणीयमस्ति।
तत् शास्त्रविवेचनं मम अस्ति। अत्र लिखितं नास्ति यत् केन कः अंशः लिखितः अस्ति, परन्तु अहमेव शास्त्रविवेचनं कृतवान् अस्मि। पुनश्च शास्त्रविवेचनं कृत्वा तेभ्यः दत्तवान्। तेन ते केन प्रकारेण कालिदास साहित्ये तस्य प्रयोगः अस्ति, अस्य प्रयोगपक्षस्य विवेचनं ते कृतवन्तः सन्ति। तत्र नाहमस्मि। यावत् पर्यन्तं ते प्रयोगपक्षस्य लेखने प्रवृत्ताः आसन् तावत् मया अन्यस्य भागस्य शास्त्रीयः पक्षः यः अस्ति तस्य लेखनं मया कृतमस्ति। वस्तुतः कठिनं भवति यत् केन प्रकारेण कुत्र कुत्र एतस्मिन् विषये के शास्त्रकाराः सन्ति, ते विवेचनं कृतवन्तः सन्ति, तेषां सर्वेषां विवेचनं, तेषां तुलनात्मकं विश्लेषणं कृत्वा स्वकीयस्य पक्षस्यापि स्थापनं मया कृतमस्ति। अस्तु, अहं प्रेषयिष्यामि। महोदय, एतदपि ईस्टर्न् बुक् लिङ्कर्स् अस्ति वा? तेनैव अस्ति। ओ अस्तु महोदय। मम अधिकाः ग्रन्थाः तेनैव सन्ति। प्रथमः ग्रन्थस्तु नागप्रकाशकः प्रकाशकतः आसीत्। प्रणमामि आचार्य रामचल। अहं निवेदयामि कि मुखपृष्ठस्य एकं छायाप्रतिं कर्षित्वा समूहे प्रेषयिष्यन्ति चेत् वरं भवति। भवतु, दास्यामि। आम्। अन्यः कोऽपि? महोदय, अत्र वयं पूर्वं पठितवन्तः स्मः यत् शृङ्गारस्य भेदद्वयं विप्रलम्भः रतिः इति। तर्हि अत्र प्रकारत्रयम् इति भवति, तर्हि द्वयोर्मध्ये मतलब कः भेदः संशयः इति? वस्तुतः तेन कृतं किमस्ति यत् अयोगः अविप्रयोगः। तर्हि अयोगः इत्यत्र यदा पर्यन्तं नायक नायिकयोः मेलनं नास्ति तावत् पर्यन्तम् अयोगः। मेलनं जातं परन्तु विप्रयोगः जातः। यथा मेघदूते यक्षस्य या नायिका अस्ति यक्षिणी, तया सह तस्य मेलनम् अस्ति, सङ्गमः अस्ति। अब तदनन्तरं तस्य वियोगः जातः अस्ति, अत एव सः विप्रलम्भः, तत्र विप्रलम्भः। परन्तु अधुना तत्र नैषधीयचरिते प्रथम सर्गे नलः दमयन्त्या सह, दमयन्ती नलेन सह दर्शनमपि न कृतवती अस्ति, मेलनं न जातमस्ति। तस्मिन् समये तद्विवेचनं यत् अस्ति तत् विवेचनं कथ्यते अयोगः इति। मेघदूते विप्रलम्भः इति। अपि न संयोग अथवा संभोग श्रृंगारः, तस्मिन् समये तु द्वयोः मेलनं भवति। इत्थं त्रयः भेदाः धनञ्जयेन कृताः सन्ति। तर्हि महोदय, रत्नावल्यामपि नायक नायिकयोः मध्ये अयोगः एव अस्ति तत्र पूर्वं? यावत् पर्यन्तं नास्ति तावत् पर्यन्तम् आं महोदय, आरम्भे अयोगः एव अस्ति। आं महोदय। परन्तु अन्ये न कथयन्ति, अन्ये तु तत्र विप्रलम्भमेव स्वीकुर्वन्ति। तत्रापि विप्रलम्भ विप्रयोग द्वयोः सम्यक् रूपेण, द्वयोः समान रूपेण। बढ़िया एव थी। विप्रलम्भ विप्रयोग वियोग इत्यादि रूपेण सर्वं
पर्यायवाची रूपेण अस्ति। अग्रे तस्यैव विवेचनमस्ति। संपूर्ण 10 रूपकं तु कदापि न पठितवती। अहमपि न पठितवान् आसम्। अतएव एषः विषयः तु नवीन नवीन हि प्रतीयते। नहीं, अहम यदा पठितवान् अस्मि MA कक्षायाम् इदं पुस्तकम् आसीत्, परन्तु तेषां मुण्डुकप्लुतिं ये साहित्यं पठितवन्तः, अहं तु दर्शनरूपित्यस्य आसम्। न अहं तु साहित्य साहित्यरूपे तद् अध्ययनं कृता, किन्तु मण्डूकप्लुतिं छात्ररूपेण तु मण्डूकप्लुतिं पठितवती। भवति अनेनैव प्रकारेण भवति, परन्तु अत्र तु ज्ञानार्थम् अस्ति। अत्र अतएव रुचिम् अस्ति। नहीं, यदि कथयिष्यति तर्हि सम्पूर्णं शृङ्गाररसस्य पूर्णं विवेचनं करिष्यामि। यदि सम्भवः अस्ति तर्हि तु भवतु अस्ति एव। केचन एव अंशाः भवतु किञ्चित् झटित्या भवेत् सर्वं भवेत् वाचनं भवेत्। नहीं, बहुत अस्ति। एकस्य दिवसस्य अधिकस्य समयः भविष्यति। भवतु। आं महोदय, यतोहि 10 रूपकस्य पूर्वभागस्य सर्वत्र पाठनं भवति, किन्तु अस्य भागस्य भवति एव न। प्रथमप्रकाशस्य भवति, परन्तु चतुर्थेव प्रकाशे रसविवेचनम् अस्ति। रसविवेचने एषः किञ्चित् भिन्नतया विवेचनं कृतवान् अस्ति। अहमपि न पूर्वं ज्ञातवान् आसम्। यदा अधुना पठामि तदा ज्ञातं यत् अत्र तु किञ्चित् भिन्नम् अस्ति विवेचनम्। तर्हि अत्र शास्त्रसंरक्षणमपि अस्ति, अस्माकं कृते बहु लाभः अपि अस्ति। निश्चयेन शास्त्रसंरक्षणम् अस्माकं संस्कृतभारत्याः एकम् इदमपि उद्देश्यम् अस्ति यत् शास्त्रस्य संरक्षणं भवेत्। तर्हि शास्त्रसंरक्षणं वयं कुर्मः। सम्भाषणतः शास्त्रसंरक्षणपर्यन्तं। नहीं, ये अस्माकं अधिकारिणः सन्ति, ते कथयन्ति यत् भवान् अपि सम्भाषण शिबिरादिकं करोतु। अहं कथयामि यत् तत्र मनः न रमते। अतएव भवद्भिः तावत् बहु उत्तमतया विवेचयन्ति, अत एव अस्य उचितमस्ति यत् शास्त्रसंरक्षणमपि अस्माकम् उद्देश्यम् अस्ति, परन्तु शास्त्रसंरक्षणं संस्कृतभारत्यां शास्त्रसंरक्षणं पश्चात् आगतं। पूर्वं तु शास्त्र सम्भाषण शिबिरम् एव महत्वपूर्णम् आसीत्। सम्भाषणम् अस्माकं साधनमस्ति, लक्ष्यं तु रक्षणमेव अस्ति। लक्ष्यं तु इदमेव अस्ति। तो भवन्तः तु लक्ष्यस्य प्रतिपादनं कुर्वन्ति, अत एव बहु साधनं। लक्ष्यस्य भवतु। अनेन तु भाषा दृष्ट्यापि तु विवेचनं जायते। अत्र मध्ये मध्ये अहमपि किञ्चित् भाषा दृष्ट्यापि तु कथयामि। अत्र तु सरलसम्भाषणेन एव पाठनं भवति, अत एव सम्भाषणमपि मध्ये तु चलति एव। अहं तु सरलरीत्या एव वदामि। बहु सरलमस्ति। आं महोदय, भाषायाः इतोपि व्याकरणस्य ज्ञानं सर्वं भवति अत्र। प्रतिदिनं संस्कृतमाध्यमेन यदि पठनं भवति चेत् तर्हि तु बहु वरं भवति खलु। सर्वत्र तु एवं न भवति। यदि विभागे पाठनं भवति चेत् सर्वत्र ये जनाः ये अध्यापकाः भवन्ति ते तु प्रायः ते संस्कृते न पाठयन्ति खलु। अतः अत्र तु भाषायाः अपि संरक्षणं जातं, शास्त्रे सह भाषायाः अपि अध्ययनं सञ्जातम्। सत्यं। सम्प्रति 25 दिनाङ्के नालन्दा महाविहारे
या संगोष्ठी आसीत् तत्र शताधिकाः जनाः आसन्, परन्तु तत्र चत्वारः एव वक्तारः आसन्। गोपबन्धु मिश्रः आसीत्, राजीव रंजन सिंह आसीत्, श्री प्रकाश पांडेय आसीत्, अहम् आसम्। तत्र राजीव रंजन सिंह महोदयः संस्कृत भारत्याः नामोल्लेखं न कृतवान्, परन्तु सः उक्तवान् यत् जनाः कथयन्ति सरल भाषा भवेत्। अरे सरल भाषा कथं भवेत्? सः उक्तवान् यत् गतवान् कथम्, अगच्छत् कथम्। परन्तु तत्र अस्ति किं यत् गतवान् यदि कोऽपि ज्ञास्यति सः लेखनम् अथवा सम्भाषणं तु करिष्यति न, सरलरीत्या करिष्यति। गतवान् अपि तु पाणिनिना एव प्रतिपादितमस्ति, परन्तु सः कथयति न, इत्थं न पूर्णतया प्राञ्जल भाषा भवेत्। अरे प्राञ्जल भाषा कथं भविष्यति? पूर्वं सामान्य रूपेण भाषा आगच्छेत्, तदनन्तरं प्राञ्जल भाषा भविष्यति। प्रारम्भतः एव प्राञ्जल भाषा कथं भविष्यति? परन्तु तस्य एषः एव आसीत् विचारः। अस्तु, अहं तु प्रायः मिथिला विश्वविद्यालये स्नातकोत्तर संस्कृत विभागे यथा संस्कृत सम्भाषणं चालितवान्, तत्रैव रामस्य कृते यत् कृते शब्दस्य प्रयोगः यदा करोमि स्म तदानीं समये नामं न वदिष्यामि, भवतः कृते उक्तवान् आसम् अहं। तदानीं समये ते भवन्तः तत्र प्रोभिषु रूपेण तत्र कामेश्वर सिंह विश्वविद्यालये आसन् भवन्तः। तत्र अहं भवतः सह मेलनमपि कृतवान् आसम् तस्मिन् समये। तर्हि ते उक्तवन्तः, भवान् किं करोति रे, रामस्य कृते एवं करोति प्रयोगः, एवं करोति प्रयोगः। तदानीं समये ठाकुरजी महोदय आसीत्, श्रीवर्धन ठाकुरजी महोदय। अनन्तरं ते विभागे आगतवान्, तर्हि ते उक्तवन्तः काव्यं यशसे अर्थकृते व्यवहारविदे एवं अत्र अस्ति, तर्हि अत्र किम् अस्ति? काव्यं यशसे अर्थकृते व्यवहारविदे अत्र मठः प्रयोगः कृतवन्तः, तर्हि अत्र किम् अस्ति? अनन्तरं ते तूष्णीम् नहीं जनाः सन्ति केचन ये सरलता कठिनं पर्यन्तं तत्रैव नियमः अपि वर्तते। भवतु तर्हि शान्तिपाठः भवेत्। आं महोदय, सुश्री कालिन्दी पाण्डे महोदय शान्तिपाठं कुर्वन्तु। ॐ सहना भवतु, सहनो भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अत्रापि उच्चारणे दोषः आसीत्, तेजस्वी नावधीतमस्तु। तेजस्वी इत्यत्र ह्रस्वीकारः अस्ति। अत्र नपुंसक लिङ्गे अस्ति, अतएव तेजस्वी शब्दः ह्रस्वीकारान्तः अस्ति। अतएव तेजस्वी इति शब्दः न भवेत्, लालू इत्यस्य पुत्रस्य उल्लेखः न भवेत्। तेजस्वी नावधीतमस्तु मा विद्विषावहै। अस्तु, क्षम्यतां। प्रणमामि आचार्य, प्रणमामि आचार्य। प्रणमामि सर। नमो नमः महोदय। नमो नमः महोदय।